गुरुभ्यो नमः श्रीमद्भगवद्गीता गुरु श्री पदमूडवध्यायं क्षेत्रक्षेत्रज्ञविभागयोगम् श्लोकमुनादित्वान्निर्गुणत्वात् निर्गुणत्वात् परमात्मायमव्ययः ఓ అర్జున పరమాత్మ నాశము లేనిది అనాది అయినది భౌతిక లక్షణములు ఏవీ లేనిది దేహములోనే స్థితమై ఉన్నా అది ఏమీ చేయదు మరియు భౌతిక శక్తిచే ఏమాత్రం కలంకితము కాదు अनादित्वान्निर्गुणत्वात् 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 परमात्मायमव्ययः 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 अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि शरीरस्थोऽपि कौन्तेय कौन्तेय शरीरस्थोऽपि कौन्तेय शरीरस्थोऽपि कौन्तेय न करोति न करोति न लिप्यते न लिप्यते न करोति न लिप्यते न करोति न लिप्यते शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते शरीरस्थोऽपि कौन्ते <Académ Phys empezar second> अनादित्वान् निर्गुणत्वात् अनादित्वान् निर्गुणत्वात् अनादित्वान् निर्गुणत्वात् अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः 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 अनादित्वान् परमात्मायमव्ययः अनादित्वा निर्गुणत्वात् परमात्मायामव्ययः शरीरस्थोऽपि शरीरस्थोऽपि कौन्तेय कौन्तेय शरीरस्थोऽपि कौन्तेय शरीरस्थोऽपि कौन्तेय न करोति न करोति न लिप्यते न लिप्यते न करोति न लिप्यते न करोति न लिप्यते शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वान् निर्गुणत्वात् अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते न करोति न लिप्यते अनादित्वा निर्गुणत्वात् अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय शरीरस्थोऽपि कान्तेय न करोति न लिप्यते न करोति न अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते कौन्तेय न करोति न अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः अनादित्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वानिर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वानिर्गुणत्वात् परमात्मायमव्ययः ौन्तेय न करोति न लिप्यते अनादित्वान्निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वान् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वान् परमात्मायमव्ययः अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वान् निर्गुणत्वात् परमात्माय अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः ouais शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वान्निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वान् परमात्मायमव्ययः कौन्तेय न करोति न लिप्यते अनादित्वान्निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः ीरस्थोऽपि कौन्तेय न करोति न लिप्यते निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वा निर्गुणत्वात् लिप्यते अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽभि कौन्देय न करोति न लिप्यते अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽभि कौन्देय न करोति न लिप्यते सर्वम् श्रीकृष्णार्पणमस्तु